नमस्काराः मित्राणि सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे अद्य 42-द्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे द्युधातुम् आरभ्य ष्टुयस्तुतौ इति धातुपर्यन्तं चतुर्णां धातूनां सर्वेषु लकारेषु रूपाणि यथास्थलं साधयित्वा प्रक्रियां प्रदर्श्य निगदितानि। ततः अग्रे अद्य ब्रूञ् व्यक्तायां वाचि इति धातोः रूपाणि उच्यन्ते। स्पष्ट शब्दोच्चारणे अर्थे धातुरयं वर्तते। ईत् वर्तते, ईत्वात् उभयपदी अस्ति। ब्रू धातुरस्ति, तस्य लटि लकारे रूपाणि वक्तव्यानि। प्रथमं प्रक्रिया प्रदर्शन या ब्रू धातोः लटि लकारे परस्मैपदे प्रथम पुरुषैक वचने तिपि किं भवति? अत्र लडादेशानां तिबादीनां पंचानां परस्मैपदसंज्ञकानां तिप् तस् झे सिप् हस् इत्येतेषां स्थाने नलादीन् पंचादेशान् विधातुं किंच धातोः ब्रू इत्यस्य स्थाने आहादेशं विधातुं सूत्रम् उपन्यस्यते। सूत्रमस्ति ब्रुवः पंचानामादित आहो ब्रुवः। प्रथमः ब्रुवः इति यः शब्दः तत्र पंचम्येकवचनं वर्तते। अन्तिमः यः ब्रुवः इति शब्दः तत्र षष्ठ्येकवचनं वर्तते। अत्र सूत्रे विदो लटो वा इति सूत्रात् लटः इति पदस्य अनुवृत्तिः अस्ति, वा इति पदस्य च अनुवृत्तिरस्ति। किंच परस्मैपदानां णलतुषुस्थलथुसणल्वमाः इति सूत्रस्य अनुवृत्तिरस्ति। अतः अस्य सूत्रस्य अर्थः एवं प्रकारेण संजायते। ब्रुवः इत्यत्र पंचमी उक्ता, तस्मात् द्युत्योत्तरस्य इति परिभाषया परस्य इत्यस्य अर्थलाभो भविष्यति। ततः अर्थो भवति ब्रुवः परस्य अथवा विहितस्य लटः। ब्रुवः इति पंचम्यन्तस्य अन्वयः अस्ति अनुवृत्तेन लटः इति पदेन सह। ब्रू धातोः विहितः यः लट् लकारः, तस्य लकारस्य स्थाने आदेशाः ये परस्मैपदसंज्ञकाः पंच, परस्मैपदानाम् अत्र वर्तते पंचानाम् आदितः पंचानां। लटः स्थाने आदिष्टानां परस्मैपदसंज्ञकानाम् आदितः पंचानां। के सन्ति ते आदितः पंच? तिप् तस् झि सिप् हस् एते पंच सन्ति। एतेषां पंचानां प्रत्ययानां स्थाने आदेशाः भवन्ति। के नलादयः पंच स्थानिनः पंच सन्ति, तर्हि तेषां स्थाने आदेशाः अपि यथाक्रमं यथासंख्यं पंचैव भवन्ति। प्रतिवादीनां पंचानां स्थाने
णलादयः पंच आदेशाः भवन्ति। केषां तिवादीनां? ये लटः स्थाने विहिताः सन्ति, परस्मैपदसंज्ञकाः सन्ति। कस्मात् धातोर्विहितस्य लटः स्थाने? तब्रुवः। ब्रूधातोः विहितस्य लटः स्थाने परस्मैपदसंज्ञकानां तिवादीनां पंचानां स्थाने णलादयः पंच आदेशाः वा भवन्ति। विदो लटो वा इति सूत्रात् वा इत्यपि पदम् अनुवृत्तम् अस्ति। विकल्पेन भवन्ति णलादयः आदेशाः, पक्षे तिवादयः एव तिष्ठन्ति। एकं कार्यं तु इदं जातं, लडादेशानां तिवादीनां पंचानां स्थाने नलादयः पंच आदेशाः भवन्ति। अपरम् अपि कार्यम् अनेन सूत्रेण विधीयते। तत् किम्? आहो ब्रुवः। ब्रुवः इत्यत्र षष्ठी वर्तते, षष्ठी स्थाने योगात् स्थान निरूपित संबंध अर्थः वर्तते। अतः ब्रुवः स्थाने आहः आदेशो भवति, कार्यद्वयं भवति। तिवादीनां स्थाने नलादयः आदेशाः, पंचानां स्थाने पंच, किंच धातोः ब्रू इत्यस्य स्थाने आह इति आदेशः। आह इत्यत्र अकारः उच्चारणार्थः वर्तते। वस्तुतः आदेशः हकारान्तः अस्ति। उच्चारणसौविध्याय मुखसुखाय आहः इति अकारान्तम् उच्चार्य तस्मात् सुविभक्तिः कृता अस्ति। सूत्रस्य अस्य अर्थः स्पष्टतया अवगतः? अवगतः? कश्चन सन्देहस्तु नास्ति। अतः एव वृत्तिरस्ति ब्रुवो लटः परस्मैपदानाम् आदितः पंचानां नलादयः पंच वा स्युः। ब्रुवश्च आहादेशः, ब्रूधातोः स्थाने आहादेशश्च भवति। अकार उच्चारणार्थ स्पष्टम् उल्लिखितम्। आदेशे आह इत्यत्र अकारः उच्चारणार्थः वर्तते। उच्चारणं कारयित्वा सः अकारः निवर्तते, तेन आदेशः हकारान्तः अस्ति। इदानीं रूपाणि साधनीयानि। ब्रूधातोः लटः स्थाने परस्मैपदसंज्ञकः प्रथमपुरुषैकवचने तिप् आदेशः इति उक्तं प्राक्। किं रूपम् अस्ति? ब्रूति। अत्र इदं सूत्रं प्रवर्तते। ब्रुवः पंचानाम् आदितः आहो ब्रुवः। ब्रूधातोः परः, ब्रूधातोः विहितः परस्मैपदसंज्ञकः यः तिप्, तस्य तिपः स्थाने णल् तेनैव क्रमेण भवति। तिपः णल्, तसः अतुस्, झेः उस्, सिपः थल्, थसः अथुस्, एते पंचैव भवन्ति। तिपः स्थाने णल् आदेशो जातः, तत्र अनुबन्धलोपे अकारः शिष्यते। ब्रूधातोः स्थाने आहादेशो जातः, आह इति हकारान्तः आदेशः अस्ति। अग्रे णल् प्रत्ययस्य अकारः वर्तते। तयोः धातुप्रत्यययोर्योगे रूपं सिद्धम् आह। आह इत्यस्य अर्थो भवति ब्रवीति। पक्षे ब्रवीति इत्यपि रूपं साध्यते। एवं द्विवचने तसः स्थाने अतुषादेशे किं रूपं साध्यते? आहतुः। बहुवचने झेः स्थाने उसादेशे आहुः। प्रथम पुरुषे त्रिष्वपि वचनेषु एतानि त्रीणि रूपाणि साधितानि। आह, आहतुः, आहुः। इदानीं मध्यम पुरुषैकवचने सिपः स्थाने थलि आदेशे धातोः ब्रू इत्यस्य आहादेशे कृते किं रूपं जातम्? आह थ। अत्र धातोः हकारस्य स्थाने प्राप्तं धत्वं
ओढ इति सूत्रेण ढत्वं प्राप्तं थकारे परे झलि परे तं ढत्वं बाधित्वा हकारस्य स्थाने थकारादेश विधानार्थं सूत्रं वर्तते। तत् सूत्रं किमस्ति? आहस्थः। झलि परे, झलो झलि इति सूत्रात् झलि इति पदस्य अनुवृत्तिरस्ति, अतः झलि परे आहः स्थाने थः थकारः आदेशो भवति। आह धातोः हकारस्य स्थाने थकारः आदेशो भवति ढत्वं बाधित्वा। अवगतम्? तर्हि हकारस्य स्थाने थकारादेशे कृते किं रूपं जातम्? आथ थ। पूर्वथकारस्य खरिच इति चर्त्वेन तकारे आत् थ सम्मेलने आत्थ इति रूपं सिद्धम्। अग्रे पंक्तिरस्ति। ब्रुव इट इति सूत्रानन्तरं कास्ति पंक्तिः? आत्थ इत्यत्र स्थानिवद् भावात् प्राप्तोऽयं झलि इति थत्वविधानान् न भवति। सूत्रमस्ति अग्रे ब्रुव इट। अनेन सूत्रेण किं भवति? ब्रू धातोः परस्य हलादेः पितः ईट आगमो भवति। अयम् आगमः आत्थ इत्यत्र कस्मात् न भवति इति मनसि प्रश्नः अस्ति। यद्यपि अत्र ब्रू धातोः स्थाने आहादेशो जातः, परन्तु स्थानिवद् भावेन तत्र आहादेशे स्थानिनः ब्रू इत्यस्य बुद्धिः संजायते। स्थानिवदादेशो नल् विधौ। आत्थ इत्यत्र यः आहादेशः तत्र स्थानिवद् भावेन ब्रू इति बुद्धिं कृत्वा ब्रू धातोः परस्य पितः हलादेः पितः ईडागमो भवति। हलादिः पित् वर्तते थल्। सिप् पित् अस्ति, तस्य आदेशः थल् वर्तते, सोऽपि स्थानिवद् भावेन पित् अस्ति। हलादिः यः पित् वर्तते थल्, तस्य थलः ईटा ईडागमेन भाव्यं। सः ईडागमः कथं न भवति इति मनसि प्रश्नः अस्ति। यदि ईट् भविष्यति तदा तु आत्थ इति रूपं न भविष्यति। रूपं साधयित्वा दर्शितं किम्? आत्थ। अत्र आत्थ इत्यत्र ब्रुव ईट् इति सूत्रेण ईडागमः कस्मान्न भवति इति यः प्रश्नः मनसि आयातः, तस्य समाधानं लिखितम्। आत्थ इत्यत्र स्थानिवद् भावात् प्राप्तोऽयम्। प्रश्नः उचितः अस्ति। अयम् ईडागमः प्राप्तः। कथं प्राप्तः? आहादेशस्य स्थानिवद् भावेन। आहादेशे ब्रू बुद्धिं कृत्वा। तस्मात् परस्य हलादेः पितः थलः ईडागमः प्राप्तः इति प्रश्नः सम्यक् वर्तते। तर्हि कथं न भवति? समाधीयते झलि इति थत्वविधानान् न भवति। इदानीं विचारयन्तु। यदि आत्थ इत्यत्र थलः ईडागमः स्यात्, पूर्वं धातुः कः अस्ति? आह। तस्मात् परस्य थलः ईडागमः जातः। ईडागमे कृते किं रूपं जातम्? आह ईथ। इदानीम् आहस्थः इति सूत्रं कुत्र प्रवर्तेत? आहस्थ इति सूत्रेण किं भवति? किं भवति? झलि परे आहः थकारादेशो भवति। आहादेशो भवति पंचसु प्रत्ययेषु तिप्तस् जी सिप्थस् एतेषु। तिपः स्थाने ललादेशः,
स अजादिः। तसः स्थाने अतुषादेशः सोऽपि अजादिः। झेः स्थाने उषादेशः सोऽपि अजादिः। थसः स्थाने अथुषादेशः सोऽपि अजादिः। झल् परः कुत्र वर्तते? थल् इत्यत्र। थलि एव झल् थकारः परः अस्ति। तस्यापि यदि ईडागमः स्यात् तर्हि सोऽपि अजादिरेव भवेत्। तर्हि तु आहः परः थल् कुत्रापि न प्राप्येत। अतः इदं सूत्रं कुत्र प्रवर्तेत? आहस्थः इत्यस्य प्रवृत्तिः कुत्र स्यात्? एकत्रैव तु प्रवृत्तिर्भवति थलि परे। तत्रापि ईडागमे कृते जलादित्वाभावात् जलपर्कत्वाभावात् अस्य सूत्रस्य प्रवृत्तिः न स्यात्। अतः सूत्रमिदं निर्विषयं भवेत्। तस्मात् आहस्थः इति सूत्रेण झलि परे हकारस्य थकारादेश विधान सामर्थ्यात् आत्थ इत्यत्र ब्रुव ईट् इति सूत्रं न प्रवर्तते। ईडागमोत्र न भवति। अतः आत्थ इत्येव रूपं सिद्धं भवति। हकारस्य थकारे थकारस्य चर्त्वे तकारे आत्थ इति रूपं सिद्धम्। एवं च तिवादीनां पंचानां स्थाने ललादिषु आदेशेषु जातेषु ब्रूधातोः स्थाने आहादेशे कृते पंचरूपाणि सिद्धानि। आह आहतु आहुः आत्थ आहतुः। अग्रे नलादयः आदेशाः अपि न भवन्ति, धातोः आहादेशोऽपि न भवति। अयम् आहादेशः नलाद्यादेशश्च विकल्पे न भवति। नलाद्यादेशाभावपक्षे आहादेशाभावपक्षे ब्रूधातोः रूपाणि साधनीयानि। का स्थितिः वर्तते? ब्रू ति शपि शपो लुकि। किं भवति? ब्रुव ईट्। अनेन सूत्रेण ब्रूधातोः परस्य पितः हलादेः ईडागमो भवति। ब्रुव ईट् इति सूत्रं वर्तते। तत्र पदद्वयम् अस्ति। ब्रुवः इति एकं पदं पञ्चम्येकवचनान्तम्, ईट् इति द्वितीयं पदं प्रथमैकवचनान्तम्। अनुवृत्तिः का अस्ति? उतो वृद्धिर्लुकि हलि इति सूत्रात् हलि इति पदस्य अतः अर्थो जायते हलादेः विभक्ति विपरिणामेन षष्ठ्यन्तत्वेन। पितः नाभ्यस्तस्याचि पिति सार्वधातुके इति सूत्रात् पिति इति सार्वधातुके इति द्वयोः पदयोः अनुवृत्तिः कर्तव्या। विभक्ति विपरिणामेन षष्ठी विधातव्या। अर्थः कः भवति? हलादेः पितः सार्वधातुकस्य। तदपि लेखनीयम्। अत्र वृत्तौ सार्वधातुकस्य इति न लिखितम् अस्ति, परन्तु सार्वधातुकस्यैव भवति, आर्धातुकस्य न भवति। ब्रुव ईट् इति सूत्रस्य अर्थः अस्ति ब्रुवः धातोः परस्य हलादेः पितः सार्वधातुकस्य ईट् आगमो भवति। ब्रू ति इत्यत्र ब्रूधातोः परः हलादिः पित् सार्वधातुकसंज्ञकः प्रत्ययः अस्ति तिः तस्य भवति ईडागमः टित्वात् भवति आदिः। ब्रू ई ति इति रूपं जातं। धातोः गुणे टिपि प्रत्यये सार्वधातुकार्धातुकयोः इति उकारस्य गुणे ओकारे ओकारस्य अवादेशे रूपं भवति ब्रवीति। एकं रूपम् आह, अपरं रूपं ब्रवीति। द्विवचने तसि तसः पित्वा भावात् ङित्वात् तत्र ईडागमो न भवति। टिपः सिपः मिपः त्रयाणाम् एव भवति ईडागमः। त्रयः एव पितः सन्ति परस्मैपदे। आत्मनेपदे तु कोऽपि पित् नास्ति। अतः हलादित्वेपि सार्वधातुकत्वेपि तसादीनाम् ईडागमो न भवति। तसः ङित्वात् सार्वधातुकार्धातुकयोः इति प्राप्तस्य गुणस्य किङिति च इति निषेधे ब्रू तस्
सकारस्य ऋत्वे विसर्गे ब्रूतः। बहुवचने झेह अन्तादेशे झेह झकारस्य अन्तादेशे ब्रू अन्ति ङित्वात् गुणनिषेधे उकारस्य उवङि रूपं भवति ब्रुवन्ति। एवं च परस्मैपदे आहादेशाभावे रूपाणि साधितानि ब्रवीति ब्रूतः ब्रुवन्ति। मध्यम पुरुषे शिपः अपि इडागमो भवति ब्रवीषि ब्रूथः ब्रूथ। उत्तम पुरुषे मिपः अपि इडागमो भवति ब्रवीमि ब्रूवः ब्रूमः। एतेषां पदानां प्रयोगाः बाहुल्येन भवन्ति। विशेषतः पंचतन्त्रादौ ग्रन्थे कथासु तेनाहं ब्रवीमि तेन वयं ब्रूमः स आह कपोत आह सिंह आह कथा भवति कपोतादीनां सिंहादीनां तत्र एतानि रूपाणि परस्मैपदे उक्तानि तथैव आत्मनेपदे अपि रूपाणि भवन्ति। आत्मनेपदे तु आहादेशो नास्ति परस्मैपदानां तिवादीनां भवति नलादयः आदेशाः तत्रैव आहादेशाः। तो परस्मैपदे तु एकविधम् एव रूपम् आत्मनेपदे परस्मैपदे तु तिवादिषु पंचसु द्विविधं रूपम् आत्मनेपदे तु सर्वत्र एकविधम् एव रूपम्। कानि रूपाणि ब्रूते ब्रूवाते ब्रूवते ब्रूषे ब्रूवाथे ब्रूध्वे ब्रूवे ब्रूवहे ब्रूमहे। एतानि रूपाणि लटि लकारे उभयोः पदयोः उक्तानि। लिटि लकारे लिट् लकारः आर्धातुक संज्ञकः अस्ति। लिट् च लिडादेशस्तिङ् आर्धातुक संज्ञकः स्यात्। अतः तत्र ब्रूधातोः स्थाने वचादेशो भवति। अत्र ग्रन्थे कानिचन रूपाणि उक्तानि ब्रवीति ब्रूतः ब्रुवन्ति परस्मैपदे प्रथम पुरुषे ब्रूते इति आत्मनेपदे प्रथम पुरुषे एकवचने। अग्रे उक्तम् आर्धातुकाधिकारे आर्धातुके इति सूत्रस्य अधिकारे सूत्रं वर्तते ब्रुवो वचिः ब्रूधातोः स्थाने वचिः आदेशो भवति। अत्रापि इकारः उच्चारणार्थः वच् इति आदेशः अस्ति। ब्रूधातोः स्थाने वच् आदेशो भवति कुत्र आर्धातुक लकारेषु लिटि लुटि लृटि आशीर्लिङ्गि लुङि लृङि एतेषु षट्सु लकारेषु वचादेशो भवति। अतः वच धातोः रूपाणि सिद्ध्यन्ति। तो लिटि लकारे ब्रुवो वचिः इति सूत्रेण ब्रूधातोः स्थाने वचादेशे वच लिट् लिटः स्थाने तिवादेशे तिपः स्थाने णलादेशे वच धातोर् द्वित्वे वच वच हलादिशेषे वच अभ्यासे यः वकारः तस्य संप्रसारणं भवति। केन सूत्रेण संप्रसारण विधायकं सूत्रं वदन्तु। अभ्यासे लिट्यभ्यासस्योभयेषाम् उभयेषां केषाम् उभयेषां ग्रह्यादीनां वच्यादीनां च। ग्रहिज्या वै व्यधि वष्टि विचति वृष्यति पृच्छति भृजतीनां ङिति च एते ग्रह्यादयः अवच्यादयः वचि स्वपि यजादीनां किति। तो अयं वच धातुः वच्यादिः अस्ति। वच्यादित्वात् लिट्यभ्यासस्योभयेषाम् इति सूत्रेण अभ्यासे किं भवति संप्रसारणं। संप्रसारणं नाम यणः स्थाने इक् आदेशः यण वर्तते वकारः तस्य स्थाने इक् भवति उकारः। संप्रसारणाच्च इति उकारात् परस्य अकारस्य पूर्वरूपे उ वच् नलहणित्वात् उपधायाः अकारस्य धातोः वृद्धिः। अतः उपधायाः उवाच सम्मेलने उवाच। द्विवचने तसः अतुसादेशे तस्य असंयोगाल्लिट्कित् इति कित्वात् द्वित्वात् प्रागेव संप्रसारणं भवति वचि स्वपि यजादीनां किति। तशादयः प्रत्ययाः कितः सन्ति। कित्सु प्रत्ययेषु पूर्वं संप्रसारणं तदनन्तरं द्वित्वम्
संप्रसारणे कृते वच इत्यस्य रूपं भवति उच् उच् इत्यस्य द्वित्वे कृते उच् उच् अतुस् अभ्यासे हलादिशेषे चकारलोपे उ उच् अतुष शवर्ण दीर्घे ऊच अतुस् सम्मेलने ऊचतुस् ऋत्वे विसर्गे ऊचतुः एवं बहुवचने ऊचुः उवाच ऊचतुः ऊचुः मध्यम पुरुषैक वचने शिपः थलि थलः वलाद्यार्धातुकत्वात् तस्य एकाच उपदेशे नुदात्तात् इति इडागमे प्राप्ते तस्य निषेधो भवति एक आर्धातुकस्य बलादेः इति प्राप्तस्य इडागमस्य एकाच उपदेशे नुदात्तात् इति निषेधः प्राप्तो भवति। अनिट कारिकासु पठितः अयं वच् शक्लृ पच मुच रिच वच विच सिच प्रच्छत्याजनिजिर्भजः तत्र चान्तेषु अस्य पाठो वर्तते अनिट वर्तते अनित्वात् एकाच उपदेशे नुदात्तात् इति निषेधे प्राप्ते क्रादिनियमेन इडागमः प्राप्तो भवति पुनः भारद्वाज नियमेन इडागम विकल्पो भवति थलि इडागम पक्षे उबचिथ इडागमा भावे उबचथ चकारस्य चोकुः इति कुत्वे उबक्थ उबचिथ उबक्थ इति रूपद्वयं लिखितं भवेत् लिखितम् अस्ति उवाच ऊचतुः ऊचुः उबचिथ उबक्थ अग्रे ऊचथुः ऊच उत्तम पुरुषैक वचने हणलः विकल्पेन नित्वात् नित्वपक्षे उवाच णित्वाभाव पक्षे उवच अग्रे ऊचिव ऊचिम क्रादिनियमेन वमयोः नित्यम् इडागमः एवं परस्मैपदे रूपाणि उक्तानि तथैव आत्मनेपदे ऊचे ऊचाते ऊचिरे ऊचिषे ऊचाथे ऊचिद्वे ऊचे ऊचिवहे ऊचिमहे लुटि वक्ता वक्तारौ वक्तारः वक्तासि वक्तास्थः वक्तास्थ वक्तास्मि वक्तास्वः वक्तास्मः आत्मनेपदे वक्ता वक्तारौ वक्तारः वक्तासे वक्तासाथे वक्ताद्वे वक्ताहे वक्तास्महे वक्तास्महे लिटि वक्ष्यति वक्ष्यतः वक्ष्यन्ति वक्ष्यसि वक्ष्यतः वक्ष्यत वक्ष्यामि वक्ष्यावः वक्ष्यामः आत्मनेपदे वक्ष्यते वक्ष्येते वक्ष्यन्ते वक्ष्यसे वक्ष्येते वक्ष्यद्वे वक्ष्ये वक्ष्यावहे वक्ष्यामहे भवतु अत्रैव पाठविरामः। ओम शांति शांति शांति।